प्रथमवाक्यमेव अस्ति व्याकरणसम्पर्के। व्याकरणमिति शब्दस्य उत्पत्तिविषये ज्ञानं सर्वेषाम् अस्ति इति चिन्तयामि। यथा किं नाम व्याकरणम् इत्युक्ते अत्र वदति व्याकरणं शब्दशास्त्रं भवति। कदाचित् प्रश्नः भवितुमर्हति, न व्याकरणं नाम किं? व्याकरणं नाम भवति शब्दशास्त्रम् इति। बि याङ् ल्यूट् एतत् सर्वं तु अस्माकं स्मरणे भवति एव। अत्र व्याकरणशब्दस्य उत्पत्तिविषये तस्य व्युत्पत्तिविषये चर्चां न करोमि। द्वितीयं वाक्यं पश्यन्तु, एतद् अत्यन्तं महत्त्वपूर्णं भवति। प्रायः बहुवारम् नाम परीक्षासु एतद् वाक्यं पृच्छति एव। कुतः वयं शब्दानाम् उत्पत्ति, विकासः, प्रयोग इत्यादि विषये सम्यक् ज्ञानं प्राप्नुमः? तत्र भवन्तः निसन्देहेन एव तत्र चयनं कुर्वन्तु व्याकरणम् इति। इत्युक्ते व्याकरणतः एव भवन्तः शब्दानाम् उत्पत्तिः, विकासः, प्रयोग इत्यादि विषये भवन्तः सम्यक् ज्ञानं प्राप्स्यन्ति एव, अत्र संशयः एव नास्ति एव। अतः एतद् वाक्यं स्मरन्तु। प्रथमवाक्यं भवति किं नाम शब्दशास्त्रम् इत्युक्ते व्याकरणं नाम शब्दशास्त्रं भवति। शब्दानाम् उत्पत्ति, विकासः, प्रयोग इत्यादि विषये भवन्तः कुतः ज्ञास्यन्ति अथवा कुतः ज्ञानं प्राप्स्यन्ति इत्युक्ते व्याकरणतः। परवर्ती अस्ति एव व्याकरणस्य कश्चन नाम महत्त्वपूर्णं भवति। प्रारम्भिकसमये आगच्छति अक्षरम्। अक्षरात् परं वयं पदं प्रति गच्छामः। अक्षरम् अनन्तरं युक्ताक्षरं, युक्ताक्षरात् परं वयं पदं प्रति गच्छामः, पदात् परं वाक्यं प्रति गच्छामः। एतदेव अस्माकं किं भवति, पठनकौशलं भवतु अथवा लेखनकौशलस्य पाठनस्य क्रमः भवति। अतः प्रारम्भिकसमये किम् आवश्यकं भवति? अक्षरम्। अक्षरम् इत्युक्ते किं? न क्षरति इति अक्षरं, यस्य क्षयः एव न भवितुमर्हति तदेव भवति अक्षरम्। परवर्ती समये अस्ति एव वर्णाः इति। वर्णसम्पर्के भवन्ति यदि पश्यन्ति, भिन्नभिन्नस्थाने भिन्नभिन्नमतानि भवन्ति एव। अतः एतस्मिन् विषये तत्र अधिकं चर्चां न करोमि। नैकेषु स्थानेषु तत्र उल्लिखितः भवति पाणिनीयमतानुसारं वर्णानां संख्या भवति 63 अथवा 64। यदि भवन्तः तत्र व्याकरणदर्पणम् इति पुस्तकं पश्यन्ति, एतत् किञ्चित् पश्यन्तु एव कीदृशं नाम कन्फ्यूस् युक्तविषयः भवति। पाणिनिमतानुसारं वर्णसंख्या किम् अस्ति? 63 अथवा 64 अथवा 33 अथवा क्षम्यतां 63 अथवा 64 भवति। पुनश्च व्याकरणदर्पणम् इति भवन्ति यदि पश्यन्ति, सर्वकारपक्षतः प्रकाशनं भवति संस्कृतव्याकरणम् इति। तत्र उल्लिखितं भवति संस्कृतसाहित्ये अथवा संस्कृतव्याकरणशास्त्रे 49 इत्युक्ते 49 नवचत्वारिंशत् अथवा 49 वर्णाः सन्ति इति। भवन्तः यदि संस्कृतशिक्षणशिक्षादानपद्धतिपुस्तकं पश्यन्ति, तत्र किं भवति? 42 इति भवति। अतः त्रयः एव एतत्तु सर्वत्र ग्रहणीयः अस्ति। अतः एतस्मिन् विषये चर्चा न करणीया भवति। यदि परीक्षायां कदाचित् 49 आगच्छति चेत् 49 चयनं कुर्वन्तु, यदि 42 आगच्छति चेत् 42 इति क्लिक् कुर्वन्तु एव। उभयं शुद्धं भविष्यति। कदाचित् अशुद्धम् इति दर्शयति चेत् भवन्तः तत्र पुस्तकस्य नाम अपि तत्र स्थापयितुम् अर्हति, यतोहि सिलेबस् मध्ये अस्ति छात्राणाम्, अतः महत्त्वपूर्णं भवति। भिन्नभिन्नमतमस्ति तस्मिन् विषये। किमर्थम् अत्र 63 अथवा 64 वदति, किमर्थम् अत्र 49 वदति, किमर्थं 42 वदति, तस्य विषये अपि तत्र पुस्तकेषु अपि उल्लिखितः अस्ति। अतः अधिकं चर्चां तस्मिन् विषये अहं न करोमि एव। अतः यदि उभयं कदापि न आगमिष्यति, यथा 49 42 द्वयं कदापि न आगमिष्यति, कदाचित् 49 पृच्छति अथवा 42 पृच्छति, तदनुगुणं भवन्तः चयनं करिष्यन्ति। पाणिनीयमतानुसारं वर्णानां संख्या का इत्युक्ते 42 अथवा 49 अथवा 63 अथवा 64 किमपि चयनं कर्तुम् अर्हन्ति एव। अस्तु, वर्णस्य प्रकारद्वयं भवति। एकं भवति अच् वर्णाः, अनन्तरम् अस्ति हल् वर्णः। अच् इत्युक्ते किं भवति? स्वरवर्णाः। स्वरः एव अच् इति उच्यते। एतत् पाणिनेः माहेश्वरसूत्राणि सन्ति किल, 14 माहेश्वरसूत्राणि, तत्रैव अस्ति अच् इत्युक्ते स्वरः इति। सर्वे स्वरवर्णाः एव अच् प्रत्ययस्य अन्तर्भुक्ताः भवन्ति एव। परवर्ती समये अस्ति हल्। हल् इत्युक्ते भवति व्यञ्जनवर्णाः। नाम एतेषां वर्णानाम् अन्तिमस्थाने किम् अस्ति? हलन्तं भवति। अतः एते सर्वे किं भवन्ति? हल् इति उच्यते। परवर्ती समये अस्ति अयोगवः इति। केषुचित् स्थानेषु किं भवन्तः पश्यन्ति, वर्णस्य प्रकारद्वयम् इति उल्लिखितं भवति, केषुचित् स्थानेषु वर्णस्य प्रकारत्रयम् इति उल्लिखितं भवति। तत्र किं तृतीयस्थाने ते किं स्थापयन्ति? अयोगवः इति। इत्युक्ते अनुस्वार, विसर्गः, चन्द्रबिन्दु, एतानपि ते तत्र योजयन्ति एव। अस्तु, एते केचन सामान्य अंशाः आसन्। अग्रे पश्यन्तु, पुनश्च किं वदति नाम स्वरवर्णः इत्युक्ते के? अ आ इ उ रु लृ। अनन्तरम् अस्ति आ इ इत्युक्ते एते भवन्ति हर्षस्वरः। परवर्ती समये अस्ति एव अन्ये अनन्तरं ये आगच्छन्ति ते भवन्ति दीर्घस्वरः इति। पुनश्च व्यञ्जनवर्णानां संख्या पश्यन्तु। व्यञ्जनवर्णानां संख्या भवति क त आरभ्य ह पर्यन्तं।
इत्युक्ते तत्र व्यञ्जनवर्णस्य अपि भागद्वयं भवति। एकं भवति वर्गीयव्यञ्जनः, अनन्तरं भवति अवर्गीयव्यञ्जनः। वर्गीयव्यञ्जनः स्पर्शवर्णः इत्यपि उच्यते एव। वर्गीयव्यञ्जनः पञ्चभागेषु विभक्ताः भवन्ति। केचते इत्युक्ते कुचु टु तुपु, कुचु नाम क वर्ग, च वर्ग, ट वर्ग, प वर्ग, कुचु टु तु प, त वर्ग, प वर्ग, एवं प्रकारेण पञ्चवर्गीयाः सन्ति। विषयेऽस्मिन् अधिकं चर्चां न करोमि, प्रायः वर्गविषये एव सर्वेषां ज्ञानं तु भवति एव। परवर्ती समये अस्ति अवर्गीयाः। अवर्गीयाः इत्युक्ते अन्तस्थवर्णः, उष्णवर्णाः। अन्तस्थः पुनश्च उष्ण। अन्तस्थ इत्युक्ते य र ळ व, चत्वारः वर्णाः स्मरन्तु, य र ळ व। अनन्तरं किम् अस्ति? उष्णवर्णः श श श ह इत्युक्ते तालव्यस, दन्त्यस, मूर्धन्यस ह। एवं प्रकारेण उष्णवर्णानां संख्या अपि चत्वारः भवति एव। कदाचित् प्रश्नः अपि भवति एव, अन्तस्थाः कति अन्तस्थवर्णाः सन्ति, कति उष्णवर्णाः सन्ति, अथवा स इति वर्णस्य आगमनं कस्मिन् वर्गे भवति। अतः एतत् सर्वं स्मरणीयमेव सामान्यरूपेण। परवर्ती समये भवति अयोगवः। अयोगवः इत्युक्ते के? न अनुस्वारः, विसर्गः, चन्द्रबिन्दुः, एते त्रयः भवन्ति। नाम किम्? अयोगवः इति। इदानीं गणनां कुर्वन्तु, पश्यन्तु किमर्थं स 49 तत्र उक्तवान् आसीत् इत्युक्ते अन्तस्थः उष्णानां योजनं कृत्वा कति भवति? 8। इमे भवन्ति कति? नाम 25, 25, 18, क्षम्यताम् 8, 33 भवति। परवर्ती समये अतः आरभ्य लृ पर्यन्तम्, औ पर्यन्तं परवर्ती समये स्वराणां संख्या अस्ति 13। इमे आसन् एव कति? 33। अतः योजयित्वा भवति 46। 46 एतावता भवति किल। अनन्तरम् एते त्रयः अयोगवाः। अतः एवं प्रकारेण गणनां कृत्वा व्याकरणदर्पणे एव 49 वर्णः इति वदति एव। पुनरेकवारं स्पष्टतां कारयामि। प्रायतः तु सर्वेषाम् अभवत् इति चिन्तयामि। तथापि अत्र पश्यन्तु, स्वरवर्णानां संख्या आसीत् 13, अनन्तरं वर्गीयव्यञ्जनानां संख्या आसीत् 25। परवर्ती समये उष्णप् इत्युक्ते अवर्गीयव्यञ्जनः, यत्र खलु उष्णवर्णः, तदनन्तरम् आसन् किल अस्माकम् अन्तस्थवर्णः, संख्या आसीत् 8। इदानीम् अनन्तरम् आसीत् अयोगवः 3। इदानीं गणनां कुर्वन्तु, 8, 8, 16, 9, अतः 9 आगच्छति। परवर्ती समये इतः एकम् अत्र अधिकं भवति, अतः 1, 1, 2, 2, 4, एवं प्रकारेण 49 वर्णः इति तत्र च वदति व्याकरणदर्पणे। अस्तु, परवर्ती समये अग्रिमसत्रे तेषां विषये चर्चां कुर्मः एव। एतत् ज्ञातवन्तः एव वर्णानाम् उच्चारण। कदाचित् प्रश्नः भवितुम् अर्हन्ति, कति स्पर्शवर्णाः सन्ति? स्पर्शवर्णानां संख्या भवति 25। पञ्चवर्गेषु ते विभक्ताः सन्ति। अन्तस्थवर्णानां संख्या भवति 8। क्षम्यताम्, अवर्गीयव्यञ्जनानां संख्या भवति 8। तत्र अन्तस्थवर्णानां संख्या भवति 4, उष्णवर्णानां संख्या भवति 4। अयोगवाः 3 एव। एवं प्रकारेण सामान्यरूपेण स्मरन्तु एव। अग्रे किं वदति? सः वर्णानामपि भिन्नभिन्नगणेषु विभाजनं करोति। यथा स्वरभेदात् वर्णाः भिन्नभिन्नगणे आगच्छन्ति। कालभेदात् इत्युक्ते उच्चारणकालः अस्ति। ह्रस्वकालः, ह्रस्व कुत्रचित् भवति, कुत्रचित् दीर्घः भवति। उच्चारणस्थानभेदात् अपि एतेषां गणनां भिन्नभिन्नरूपेण भवति। प्रयत्नानुसारम् एतेषाम् आभ्यन्तरप्रयत्नानुसारमपि भवति, भिन्नं भिन्नं भवति। बाह्यप्रयत्नानुसारमपि एते भिन्नभिन्नरूपेण नाम गणनाम् एतेषां भवति। स्वरवर्ण इत्युक्ते किम्? स्वरवर्ण इत्युक्ते स्वयं राजन्त इति स्वरः। एतद् वाक्यं स्मरन्तु, कदाचित् परीक्षायामपि भवितुम् अर्हति। यतोहि एतादृशः प्रश्नः तु पूर्वं न आसीत्, कदाचित् इदानीं भवितुम् अर्हति। स्वरवर्ण इत्युक्ते किं? न स्वयं राजन्त इति स्वरः, अर्थात् यः स्वशक्तिद्वारा नाम उच्चारणं भवति स भवति एव स्वरवर्णः इति। किन्तु व्यञ्जनवर्णः किं भवति? स्वराणां साहाय्यं विना येषाम् उच्चारणम् असम्भवः भवति ते वर्णः एव व्यञ्जनवर्णः। अर्थात् यदि भवन्तः कु इति वदन्ति, अत्र कु इति वदन्ति, अन्तिमे किम् आगच्छति? ह्रस्वकारः आगच्छति। तदेव उच्यते किं नाम व्यञ्जनवर्ण। व्यञ्जनवर्ण क इति तु व्यञ्जनः अस्ति, किन्तु तत्र उकारः आगच्छति। अतः स्वरवर्णस्य विना, स्वरवर्णेन विना एतस्य उच्चारणं न भवति। तेन कारणेन किं भवति? ते व्यञ्जनवर्णाः भवन्ति एव, अतः व्यञ्जनवर्णः इति उच्यन्ते एव। परवर्ती समये वदति प्लूतवर्णः। प्लूतवर्णः इत्युक्ते किमपि विशेषवर्णः नास्ति। यथा स्वरवर्ण इत्युक्ते 13 वर्णाः सन्ति। व्यञ्जनवर्ण इत्युक्ते तत्र पुनश्च वर्ग्य अवर्ग्यं योजयामः चेत् 33 वर्णाः सन्ति। तद्वदेव प्लूतवर्णः इति किमपि नास्ति। यत्र प्लूत इति दर्शनीयं भवति तत्र किं करणीयम् अस्माभिः? नाम यथा अ इति वर्णस्य प्लूतः अ इति लेखनीयं,
तस्य पुरतः प्लूतः इत्युक्ते थ्री इति लेखनीयं, तेन प्लूतवर्णः इति ज्ञानम् आगच्छति एव। एतावत्पर्यन्तं स्पष्टम् इति सर्वेषां चिन्तयामि। स्वरवर्ण इत्युक्ते स्वयं राजन्ते इति स्वरः, स्वराणां विना येषां वर्णानाम् उच्चारणं न सम्भवति ते वर्णाः भवन्ति व्यञ्जनवर्णाः। प्लूत इति किमपि स्वतन्त्रवर्णः नास्ति, तत्र केवलं तस्य पुरतः थ्री इति केवलं लेखनीयमेव, तेन ज्ञानं भवति यत् एतद् प्लूतवर्णः इति। वेदेषु अधिकाधिकं दृश्यते, इदानीं तु न तथा भवति। स्वरभेदात् व्यञ्जनाः वर्णाः त्रिषु भागेषु विभक्ताः: उदात्त, अनुदात्त, स्वरित। इत्युक्ते स्वरानुसारं वर्णः त्रिषु भागेषु विभक्तः: उदात्त, अनुदात्त, स्वरित। कालभेदात् अपि तद्वदेव, त्रिषु भागेषु विभक्ताः भवन्ति। एकमात्रकालः भवति ह्रस्वस्वरः, द्विमात्रकालः भवति दीर्घस्वरः, अनन्तरं वदति प्लूतवर्णः त्रिमात्रकालः। त्रि इति तु लिखामः, अतः त्रिमात्रकालः इति वक्तुं शक्नुमः एव। यथा अ, हर्षै, हर्षौ, रु एतेषां वर्णानाम् उच्चारणसमये तथा वलस्य आवश्यकता न भवति। अतः एते वर्णाः किम् उच्यन्ते? हर्षस्वरः। ये खलु हर्षस्वरः, तेषाम् उच्चारणकालः एकमात्रकालः। एतत् स्मरन्तु एव, हर्षस्वराणाम् उच्चारणकालः एकमात्रकालः इति। परवर्ती समये वदति द्विमात्रकालः। द्विमात्रकालः केषां भवति? दीर्घवर्णानां। दीर्घ इत्युक्ते आ, इ, उ, रु इमे वर्णाः सन्ति किल, दीर्घवर्णाः। यथा पश्यन्तु, अ इति कथने यथा बलः आगच्छति ततोऽधिकं बलम् आगच्छति आ इति कथने। आ इति वदामः चेत् किञ्चित् अधिकबलम् आगच्छति, अतः तद् किम् उच्यते? द्विमात्रकालः, अर्थात् अधिकसमयः लगति, अतः द्विमात्रकालः। अ इति कथने अनुक्षणम् आगच्छति, आ इति कथने बहुकालं गच्छति, अतः तदेव उच्यते दीर्घमात्रकालः। परवर्ती समये भवति प्लूतवर्णः कः? एतेषु प्लूत केवलं तत्र एव थ्री लेखनीयम्, अतः तस्य उच्चारणसमये किञ्चित् दीर्घं भवेत् एव। प्लूत किं भवति? त्रिमात्रकालः। हर्षवर्णः भवति एव एकमात्रकालः, द्विमात्रकालः भवति एव दीर्घवर्णः अथवा दीर्घस्वरः, अनन्तरं प्लूतवर्णस्य त्रिमात्रकालः भवति एव। इदानीं पश्यन्तु, हर्षस्वरः के तद् ज्ञातव्यमस्ति। हर्षस्वरः इत्युक्ते अ, इ, उ, रु, लृ इमे सर्वे भवन्ति एव हर्षस्वरः। दीर्घस्वरः के? आ, इ, उ, रु, ए, ऐ, ओ, औ इमे चत्वारः वर्णाः भवन्ति, किं नाम दीर्घस्वरः इति। तत्र इतोपि वर्णस्य लोपः भवत्येव। एते चत्वारः वर्णाः संयुक्तवर्णाः इत्यपि उच्यन्ते एव। संयुक्तवर्णः सन्धिवर्णः इत्यपि उच्यते। यथा ए इति वर्णस्य स्वयं सृष्टिः न भवति, अ प्लस् इ, यतोहि अ प्लस् इ एतयोः मेलनेन एतस्य वर्णस्य निर्माणं भवति, अतः एतद् वर्णं किम् उच्यते? ए इति उच्यते। ऐ इति तथैव तद्वदेव भवति, किन्तु ओ इत्यस्य कथं भवति निर्माणं? अ प्लस् उ एतयोः मेलनेन ओ इति वर्णस्य उच्चारणं भवति। अस्तु, परित्यजामः एव। परवर्ती समये किं भवति? प्लूतवर्णः, यत्रापि प्लूत इति दर्शने तत्र पुरतः एवं थ्री इति लेखनीयमेव। एतावत्पर्यन्तं ज्ञानं सर्वेषाम् अभवत् इति चिन्तयामि। परवर्ती समये आगच्छति उच्चारणस्थानभेदात्। अत्यन्तमहत्त्वपूर्णं भागः भवति एव उच्चारणस्थान। उच्चारणस्थानानुसारं वर्णाः दशभागेषु विभक्ताः सन्ति। यथा कण्ठः, तालु, मूर्धा, दन्त, ओष्ठ, ओष्ठ इति ओष्ठस्थाने, नासिका, कण्ठतालु, कण्ठोष्ठः, दन्तोष्ठः, जिह्वामूल एवं प्रकारेण दशभागेषु विभक्ताः सन्ति। कदाचित् प्रश्नः भवितुमर्हति, उच्चारणस्थानानुगुणं वर्णाः कति भागेषु विभक्ताः? तत्र उत्तरं भवति दशभागेषु विभक्ताः इति। किं वदति? प्रारम्भिकसमये आगच्छति कण्ठ। के कण्ठवर्णाः इत्युक्ते अकुवविसर्जनीयानां कण्ठ इत्युक्ते अ, क वर्ग इत्युक्ते क, ख, ग, घ, व। अनन्तरं किं वदति? ह, अकुह विसर्गः ह, क्षम्यताम्, अकुह अर्थात् अ, क वर्ग, अनन्तरं ह वर्णः, अनन्तरं विसर्ग। एते सर्वे भवन्ति एव कण्ठ्यवर्णाः इति। परवर्ती समये वदति इचु यसानां तालु। इचु यसानाम् इत्युक्ते हर्षै दीर्घै, परवर्ती समये अथवा हर्ष इति वदन्तु। इचु वदति चु इत्युक्ते च वर्ग सम्पूर्ण, च, छ, ज, झ, ञ, पुनश्च य, स। एते सर्वे वर्णाः भवन्ति एव तालुत एतेषाम् उच्चारणं भवति। परवर्ती समये वदति रुटुरसाणां मूर्धा। मूर्धातः उच्चारणं केषां भवति? न रु इति वर्णस्य, परवर्ती समये ट वर्गस्य ट, ठ, ड, ढ, ण, परवर्ती समये र अस्ति, अनन्तरं श। एतेषां वर्णानाम् उच्चारणं स इत्युक्ते मूर्धन्य स, एतेषाम् उच्चारणं किं भवति? न मूर्धातः भवति। परवर्ती समये वदति
लूतु लशानां दन्ता दन्त्यवर्णः के इत्युक्ते स भवति लृ वर्गः पुनश्च ल एवं स लृ स्वरवर्णः लृ इति अस्ति स लृ वर्ग लृ वर्णः परवर्ती समये त वर्ग इत्युक्ते त थ द ध न पुनश्च ल एवं श इमे सर्वे सन्ति एव दन्त्यः परवर्ती समये वदति उपमध्यमानो ओष्ठो उ पुनश्च प उ परवर्ती समय किं भवति प इत्युक्ते प वर्गः एतेषाम् उच्चारणस्थानं किम् अस्ति न ओष्ठतः भवति परवर्ती समय वदति न्यमगणानां नासिका न्य व म ण न एतेषाम् उच्चारणस्थानं किं भवति नासिकातः भवति इत्युक्ते पश्यन्तु कीदृशं व्याकरणशास्त्रं स रचयति पाणिनि नाम यस्मात् स्थानात् यस्य वर्णस्य उत्पत्तिः भवति तं यदि स्थानं यदि वयम् अवरुद्धं कुर्मः तर्हि वयं तं वर्णं वक्तुं न शक्नुमः यथा पश्यन्तु भवन्तः नासिकं स्वीकरोतु नासिकं स्वीकृत्य न्य व ण न म इति एकवारं प्रयासं कुर्वन्तु यदि भवन्तः सफलतां प्राप्नुवन्ति तर्हि भवन्तः अवगच्छन्तु पाणिनि तथैव न लिखितवान् अस्ति इत्युक्ते कस्मात् स्थानात् कस्य वर्णस्य उत्पत्तिः स तस्मिन् समये ज्ञात्वा लिखितवान् अस्तु परवर्ती समये वदति एदौ तौ कण्ठतालु इत्युक्ते एतयोः वर्णयोः उच्चारणस्थानं भवति कण्ठतालु इदानीं भवन्तः कण्ठं रुद्धं करोतु ए इति वक्तुं प्रयत्नं करोतु न भविष्यति एव परवर्ती समये ओदौ तौ कण्ठोष्ठं ओ एतयोः वर्णयोः उच्चारणस्थानं वदति कण्ठ पुनश्च अष्ठो कण्ठम् अवरुद्धं कृत्वा भवन्तः ओ इति वक्तुं न शक्नुवन्ति अथवा ओष्ठं स्वीकृत्य भवन्तः ओ इति वक्तुं न शक्नुवन्ति एव परवर्ती समये वदति वकारस्य दन्तोष्ठं ब इति वर्णस्य तत्र किं भवति दन्त ओष्ठ एतयोः स्थानयोः उत्पत्तिः भवति जिह्वामूल्यस्य जिह्वामूलं नासिक अनुस्वारस्य नासिकातः अनुस्वारस्य उच्चारणं भवति न्यमगणानां नासिका इति वदति परवर्ती समये वदति नासिका नासिकातः अपि अनुस्वारस्य उच्चारणं भवति एतद् वर्णानाम् उच्चारणसम्पर्के आसीत् मन्ये प्रायतः सर्वेषां स्मरणे अभवत् इति परवर्ती समये प्रयत्नविषये पश्यामः एव प्रयत्नः इत्युक्ते शब्दं यदा वयम् अन्तरमस्ति प्रयत्नः इति प्रयत्नः इत्युक्ते प्रयासः वर्णानाम् उच्चारणम् एव प्रयत्नः इति उच्यते यथा आभ्यन्तरप्रयत्नः बाह्यप्रयत्नः इति तो किं वदति यत्र आभ्यन्तरप्रयत्नः इत्युक्ते आभ्यन्तरप्रयत्नः पञ्चभागेषु विभक्ताः सन्ति यथा स्पष्टः ईषत् स्पष्टः विवृतः ईषत् विवृतः संवृतः एवं प्रकारेण अस्माकम् आभ्यन्तरप्रयत्नः पञ्चभागेषु विभक्ताः सन्ति स्पष्टः ईषत् स्पष्टः विवृतः ईषत् विवृतः संवृतः के वर्णः स्पष्टवर्णः प्रारम्भिकसमये वदति सर्वे वर्गीयव्यञ्जनाः किं भवति स्पष्टवर्णाः सन्ति स्पष्टम् उच्चारणम् एतेषां भवति यथा क ख ग घ व एवं प्रकारेण सर्वे वर्गीयव्यञ्जनाः वर्गीयव्यञ्जनाः इत्युक्ते अत्र एतदपि ज्ञातव्यम् अस्माकं सर्वे स्पर्शवर्णाः अपि परवर्ती समये वदति ईषत्स्पष्ट ईषत्स्पष्ट के भवन्ति ईषत्स्पष्ट भवन्ति अन्तस्थवर्णाः यथा य र ळ व य र ळ व एते चत्वारः वर्णाः किं भवन्ति ईषत्स्पष्टाः भवन्ति परवर्ती समये वदति विवृतः विवृतः के वर्णाः न ह्रस्वः दीर्घः प्लुतः एते सर्वे वर्णाः विवृताः भवन्ति एव इत्युक्ते सर्वे स्वरवर्णाः इति चिन्तयतु एव परवर्ती समये वदति ईषद् विवृतः भवति सा श श ह इत्युक्ते उष्णवर्णाः ईषद् विवृतवर्णः स स स ह अर्थात् उष्णवर्णाः भवन्ति एव संवृतः ह्रस्व अ यथा वयं सन्धिस्थाने तत् किं कुर्मः एवं लिखामः केषुचित् स्थानेषु संवृतः भवति ह्रस्व अ केवलं ज्ञानमभवत् सर्वेषां सर्वे वर्गीयव्यञ्जनाः इत्युक्ते कतः आरभ्य म पर्यन्तं स्पष्टाः भवन्ति ईषत् स्पष्टाः भवन्ति य र ळ व विवृताः भवन्ति सर्वे स्वरवर्णाः ईषद् विवृतः भवति सर्वे उष्णवर्णाः एवं संवृतः भवति ह्रस्व अकारः एव मन्ये सर्वेषां संशयः दूरः भवति एव अनन्तरमस्ति अभ्यन्तरात् परं बाह्यप्रयत्नः तु बाह्यप्रयत्ने किं वदति न बाह्यप्रयत्नः भवति अष्टभागेषु विभक्तो भवति बाह्यप्रयत्नः बिबारः संवारः श्वासः घोषः अघोषः नादः अल्पप्राणः महाप्राणः एवं प्रकारेण विभक्ताः सन्ति एव प्रारम्भिकसमये वदति बिबार के वर्णाः
न वदति विबारः वर्गस्य प्रथमवर्णः एव विबारः। एतत् स्मरामः एव। इत्युक्ते क वर्गस्य क, च वर्गस्य च, ट वर्गस्य ट, त वर्गस्य त, प वर्गस्य प। एते सर्वे वर्णाः किं भवन्ति? विबारवर्णाः सन्ति एव। परवर्ती समये वदति संवारः। संवारः के सन्ति? ह, य, व, र, ळ। इत्युक्ते मूलतः सर्वे उष्णवर्णाः पुनश्च ल, एते सर्वे भवन्ति संवारः इति। परवर्ती समये वदति श्वासः। वर्गस्य द्वितीयवर्णः भवन्ति श्वासवर्णाः। यथा क वर्गः अस्ति, क वर्गस्य द्वितीयवर्णः कः अस्ति? क, ख। इत्युक्ते ख वर्गः एव, ख वर्णः एव भवति एव अस्माकं श्वासवर्णस्य अन्तर्भुक्तः। परवर्ती समये अस्ति घोषः। ज, स, ग, ड, द। इत्युक्ते वर्गस्य तृतीयवर्णाः परवर्ती समये अनुस्वारः, एते सर्वे भवन्ति एव घोषवर्णाः इति। परवर्ती समये वदति अघोषवर्णाः के? अघोषवर्णाः भवन्ति उष्णवर्णाः, यथा स, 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 ह इति वर्णं परित्यक्त्वा अनन्तरं विसर्गः एव। पुनश्च वदति नादः के? न व, न्य, ण, न, म। परवर्ती समये झ, भ, घ, ढ, थ, एते सर्वे भवन्ति एव नादवर्णाः। अल्पप्राणवर्णाः के? अल्पप्राणवर्णाः भवन्ति वर्गस्य प्रथम, तृतीय, पञ्चम अन्तरम् अन्तस्थवर्णाः, एते सर्वे सन्ति एव अल्पप्राणवर्णाः। महाप्राण भवन्ति वर्गस्य द्वितीय, चतुर्थ, पुनश्च उष्णवर्णाः अनुस्वार विसर्ग, एते सर्वे भवन्ति महाप्राणाः इति। भवन्तः मा चिन्तयन्तु, एतस्य PDF इत्यादिकं भवन्तः टेलिग्राम्तः एव प्राप्स्यन्ति एव। अहं कक्षा तदनन्तरमेव अहम् एतत् प्रेषयामि टेलिग्राम् मध्ये। पुनश्च एकवारं वदामि, विबारः भवति वर्गस्य प्रथमवर्णः, परवर्ती समये भवति श्वासवर्णः वर्गस्य द्वितीयवर्णः, घोषवर्णः वर्गस्य तृतीयवर्णः। परवर्ती समये वदति सः किं? नादः भवति वर्गस्य चतुर्थ, पञ्चमवर्णः इति। परवर्ती समये संवारः के भवन्ति? ह, य, र, ह, य, व, र, ळ। पुनश्च अग्रे वदति सः अघोषवर्णाः। अघोषवर्णाः भवन्ति स, स, स विसर्गः, एवं प्रकारेण भवति। परवर्ती समये अस्ति एव अल्पप्राणवर्णाः। अल्पप्राणवर्णाः भवन्ति वर्गस्य प्रथम, तृतीय, पञ्चमवर्णाः। महाप्राणवर्णाः भवन्ति वर्गस्य द्वितीय, चतुर्थ, उष्णवर्णाः, अनन्तरं विसर्ग, एते सर्वे भवन्ति एव महाप्राणवर्णाः। इदानीं कांश्चन प्रश्नान् वयं चर्चां कुर्मः। एतादृशः प्रश्नः एव परीक्षायां निश्चितरूपेण आगमिष्यति। पश्यन्तु कीदृशः प्रश्नः अस्ति। समीचीनं विकल्पं चिनोतु। सर्वे अल्पप्राणवर्णाः स्पर्शः एव। सर्वे इसस्वष्टवर्णाः अन्तस्था न। सर्वे विवृताः स्वराः। उपरोक्तो सर्वे विकल्पाः समीचीनाः। एकवारं भवन्तः सम्यक् रूपेण पश्यन्ति चेत् उत्तरं वक्तुमेव अर्हन्ति एव। समीचीनं विकल्पं चिनोतु। प्रथम विकल्पं भवति सर्वे अल्पप्राणवर्णाः स्पर्शः न। एतत् किं भवति? सम्यक् एव अस्ति एव। पश्यन्तु, स्पर्शवर्णाः इत्युक्ते क, च, ट, त, प वर्गीयाः स्पर्शवर्णाः इत्युक्ते सर्वे स्पर्शवर्णाः किं वदति सः? सर्वे अल्पप्राणाः स्पर्शवर्णाः एव इति वदति। न भवति, यतोहि वर्गस्य प्रथम, तृतीय, पञ्चमवर्णम् एव नयामः वयम् अल्पप्राणे, अतः असमीचीनमेव भवति। परवर्ती समये सर्वे इसस्वष्टवर्णाः अन्तस्था न। प्रारम्भिकसमये आम् इति आसीत्, इदानीं न इति अस्ति। इसस्वष्टवर्णान् पश्यन्तु, स्पष्ट अस्ति, अग्रे अस्ति। इसस्वष्टवर्णाः पश्यन्तु, स, स, स अस्ति, अतः अन्तस्थवर्णः न भवति, अन्तस्थ य, र, ळ, व इति आसीत् एव। परवर्ती विकल्पं पश्यन्तु, सर्वे विवृताः स्वराः। ये केपि विवृतवर्णाः सन्ति ते सर्वे विवृतवर्णाः किं भवन्ति? स्वरः भवन्ति। एतदपि किम् अस्ति? क्षणं, सर्वे विवृतः स्वरः। स्वरः इत्युक्ते ह्रस्वदीर्घप्लुतः। पश्यन्तु, अत्र विवृतवर्णः ह्रस्वदीर्घप्लुतः इति अस्ति, अतः समीचीनविकल्पः किं भवति? अत्र चतुर्थविकल्पः एव। उपरोक्त सर्वे विकल्पाः समीचीनः, एतदपि न भवति, एतदपि न भवति, चतुर्थपि नास्ति, द्वितीय नास्ति, प्रथम नास्ति, अतः सम्यक् विकल्पः अत्र किम् अस्ति? सर्वे विवृतः स्वरः इति। यतोहि विवृते के वर्णाः सन्ति? स्वरवर्णीयाः एव सन्ति। अतः आरभ्य ल पर्यन्तं तु न, क्षम्यतां, विवृतमध्ये ह्रस्वदीर्घप्लुत एते वर्णाः एव सन्ति एव। अतः आरभ्य अस्माकम् आगच्छति औ पर्यन्तम्, ए ऐ औ पर्यन्तं सन्ति। अतः सम्यक् विकल्पः अत्र
तृतीयविकल्पः अस्ति वर्णानाम् उच्चारणं किम् उच्यते वर्णानाम् उच्चारणम् उच्यते प्रयत्नः इति एतत् स्मरणे स्थापयन्तु वर्णानाम् उच्चारणं किम् उच्यते प्रयत्नः इति परवर्ती विकल्पः अस्ति पुनश्च सिचुएशन् क्वश्चन् अस्ति असमीचीनं विकल्पं चिन्वतु महाप्राणवर्णेषु वर्गस्य द्वितीय चतुर्थवर्णाः सन्ति महाप्राणवर्गे वर्गस्य द्वितीय चतुर्थवर्णाः सन्ति वा ईषस्वष्टवर्णाः अन्तस्थाः सर्वे विवृताः स्वराः न उपरोक्त सर्वे विकल्पाः असमीचीनाः अत्र असमीचीनविकल्पं चिन्वतु अत्यन्तं सरलरूपेण भवन्तः नाम वक्तुम् अर्हन्ति पश्यन्तु अत्र किमस्ति विवृत सर्वे विवृतवर्णाः स्वरवर्णाः सन्ति अत्र किं वदति सर्वे विवृतः स्वरः न इति अतः सम्यक् विकल्पः अत्र एतदेव भवति एव महाप्राणवर्णेषु वर्गस्य द्वितीय चतुर्थवर्णः अस्ति पश्यन्तु महाप्राण हाँ अस्मिन् स्क्रीन्शाट् मध्ये अस्ति पश्यन्तु वर्गस्य द्वितीय चतुर्थवर्णः अस्ति अतः अयं विकल्पः शुद्धमेव भवति एव अस्तु अग्रे पश्यामः परवर्ती प्रश्नं वर्णानाम् उच्चारणे कस्य प्रमुखभूमिका भवति यदा वर्णस्य वयम् उच्चारणं कुर्मः तस्मिन् समये कस्य प्रमुखभूमिका भवति जिह्वा दन्ता नासिका मुखं पश्यामः चेत् अत्र समीचीनविकल्पः किम् अस्ति नासिका जिह्वा इति क्षम्यतां जिह्वा इति वर्णस्य प्रमुखभूमिका भवति एव परवर्ती अस्ति माहेश्वरसूत्राणां संख्या का अस्ति अत्यन्तं सरलः प्रश्नः अस्ति माहेश्वरसूत्राणां संख्या का अस्ति उत्तरं भवति 14 इति परवर्ती अस्ति कस्यापि वर्णस्य उच्चारणाय जिह्वा मुख गह्वरस्य कञ्चिदपि स्थानं स्पर्शं करोति तदा कीदृशः प्रयत्नः आगच्छति तत्र कीदृशं प्रयत्नः आगच्छति इत्युक्ते आभ्यन्तरप्रयत्नः एव आगच्छति एव परवर्ती अस्ति एतयोः उच्चारणस्थानं किम् अस्ति उच्चारणस्थानसम्पर्कीय प्रश्नः अस्ति एतयोः उच्चारणस्थानं किम् अस्ति यदि अत्र वयं पश्यामः सम्पूर्ण यदि भवन्तः उच्चारणस्थानसम्पर्कीय अंशं यदि स्मरितवन्तः तर्हि एतस्य उत्तरं वक्तुम् अर्हन्ति एव अत्र भवति एतयोः उच्चारणस्थानं किम् एतयोः उच्चारणस्थानं भवति कण्ठतालु अतः सम्यक् विकल्पः अत्र किं भवति तृतीयविकल्पः एव भवति एव परवर्ती अस्ति के उष्मवर्णाः याराळव श श श ह अ इ उ किमपि न पश्यामः चेत् अत्र समीचीनविकल्पः किं भवति द्वितीयविकल्पः एव स स स ह इति भवति याराळव किमस्ति अन्तःस्थवर्णाः सन्ति अ इ उ ह्रस्वस्वराः सन्ति अतः किमपि न अपि अशुद्धं भवति अतः सम्यक् विकल्पः अत्र किम् अस्ति के उष्मवर्णाः स स स एते भवन्ति एव उष्णवर्णाः इति परवर्ती प्रश्नः अस्ति वन्य व न्य ण न म वर्णानाम् उच्चारणस्थानं किम् अस्ति नासिका नासिकाकण्ठ नासिकाओष्ठ नासिकाजिह्वा अत्र यदि पश्यामः चेत् सम्यक् विकल्पः किं भवति नासिका इति न्यमगणानां नासिका इति सूत्रमस्ति एव प्रयत्नः कतिविधः दशमप्रश्नः अस्ति प्रयत्नः कतिविधः प्रयत्नः द्विविधः भवति एकं भवति आभ्यन्तरप्रयत्नः अन्यम् एकं भवति बाह्यप्रयत्नः इति परवर्ती अस्ति आभ्यन्तरप्रयत्नः कति भागेषु विभक्तः आभ्यन्तरप्रयत्नः अस्माकं पञ्चभागेषु विभक्ताः सन्ति एतत् स्मरन्तु एव आभ्यन्तरप्रयत्नः कदाचित् परीक्षायाम् आगन्तुम् अर्हति आभ्यन्तरप्रयत्नः कति भागेषु विभक्तः पञ्चभागेषु एकं भवति स्पष्ट ईषस्पष्टः विवृतः संवृतः परवर्ती समये ईषद्विवृतः इति परवर्ती अस्ति क्षम्यतां कस्य उच्चारणस्थानं किम् अस्ति क इति वर्णस्य उच्चारणस्थानं किम् अस्ति स्पष्टः ईषस्पष्टः विवृतः संवृतः क इति वर्णस्य उच्चारणस्थानं भवति एव क्षम्यतां क इति वर्णस्य उच्चारणस्थानं भवति स्पष्टः इति यतोहि सर्वे किं भवन्ति वर्गीयाः अथवा स्पर्शवर्णाः एव स्पष्ट इत्यस्य अन्तर्भुक्ताः भवन्ति परवर्ती प्रश्नः अस्ति पश्यन्तु बाह्यप्रयत्नः कति भागेषु विभक्तः बाह्यप्रयत्नः अस्माकं कति भागेषु विभक्तः इति प्रश्नं करोति एव सम्यक् विकल्पः अस्ति 8 भागेषु विभक्तः इति एकवारं तेषामपि नाम अहं स्मारयामि अत्र एतत् स्मरणे स्थापयन्तु बाह्यप्रयत्नानां संख्या भवति 8 ते च भवन्ति एव भवन्तः स्वयमेव अत्र द्रष्टुं वक्तुम् अर्हन्ति विबारः संबारः श्वासः घोषः अघोषः नादः अल्पप्राणः महाप्राणः एवं प्रकारेण विभक्ताः सन्ति एव पुनरेकवारं वदामि विबारः संबारः श्वासः घोषः अघोषः नादः पुनश्च अल्पप्राणः महाप्राणः इति परवर्ती अत्र पश्यन्तु संस्कृतवर्णमालायां वर्णानां संख्या अत्र अहम् उक्तवान् आसं किल यदि 64 आगच्छति 49 आगच्छति 42 आगच्छति समस्या अन्यथा समस्या नास्ति संस्कृतवर्णमालायां वर्णानां संख्या अस्ति 42 इति परवर्ती प्रश्नं प्रति गच्छामः
अको विसर्जनीयानां किं भवति? अको विसर्जनीयानां कण्ठः इति भवति। परवर्ती समये अस्ति व वर्णस्य उच्चारणस्थानं किम् अस्ति? वकारस्य उच्चारणस्थानं किम् इति अत्र प्रश्नं करोति एव। उच्चारणस्थानसम्पर्के सन्दर्भात् पुनश्च एकं प्रश्नम् आगच्छति, वकारस्य स्थानं, वकारस्य उच्चारणस्थानं किम् अस्ति? दन्तः अथवा नासिका, नासिकाकण्ठ, दन्तोष्ठ अथवा नासिका जिह्वा। जिह्वां विना तु कस्यापि न भवति एव। हाँ, कदाचित् नासिकां प्रति जिह्वा न गच्छति एव। अस्तु, अत्र किं वदति? वकारस्य उच्चारणस्थानं किम् अस्ति? वकारस्य उच्चारणस्थानं भवति दन्तोष्ठ इति। परवर्ती अस्ति यवर्णस्य उच्चारणप्रयत्नः। य इत्युक्ते आगच्छति अन्तस्थवर्णः। य इत्यस्य उच्चारणस्थानं किम् अस्ति? स्पष्टः, ईषत्स्पष्टः, संवृतः, निवृतः। यकारस्य उच्चारणस्थानं कस्मिन् क्षेत्रे आगच्छति? स्पष्टः अथवा ईषत्स्पष्टः, संवृतः अथवा निवृतः। य इति वर्णस्य उच्चारणस्थानं भवति ईषत्स्पष्टः इति। एतत् स्मरणे स्थापयन्तु। परवर्ती अस्ति 18 प्रश्नः, के ईषत्स्पष्टवर्णाः, ईषत्स्पष्टवर्णाः के इति अत्र प्रश्नं करोति। सा सा साः याराळव अनुस्वारविसर्ग किमपि न। पश्यामः चेत् अत्र समीचीनविकल्पः अस्ति याराळव इति। इमे चत्वारः वर्णाः ईषत्स्पष्टवर्णाः भवन्ति एव। व न्य ण न म वर्णानाम् उच्चारणस्थानं किम् अस्ति? न्य म व ण न एतेषाम् उच्चारणस्थानं किम् अस्ति? नासिका, नासिकाकण्ठ, नासिकाओष्ठ, जिह्वा, नासिकाजिह्वा। पश्यामः चेत् न्यमगणानाम् उच्चारणस्थानं भवति नासिका इति। एतेषाम् उच्चारणं नासिकातः भवति एव। अल्पप्राणानां संख्या का? 17, 19, 18, 12। कति अल्पप्राणवर्णाः सन्ति इति अत्र प्रश्नं करोति एव। एकवारं पश्यन्तु अल्पप्राणविषये अत्र किं वदति। वर्गस्य प्रथम, तृतीय, पञ्चम इत्युक्ते पञ्चवर्गाः सन्ति। प्रत्येकवर्गतः एव वर्णत्रयम् इत्युक्ते किं भवति? पञ्चवर्गेषु 15 संख्या इति आगच्छति। परवर्ती समये सः किं वदति? पुनश्च अन्तस्थवर्णः। अन्तस्थवर्णः इत्युक्ते यरळव इत्युक्ते तर्हि आहत्य संख्या का भवति? 15 पुनश्च 9 इत्युक्ते संख्या आहत्य भवति एव अस्माकं 19 इति। अतः संख्या सम्यक् विकल्पः भवति एव 19 इति। अल्पप्राणां संख्या 19 अस्ति एव। तर्हि मित्राणि एतद् अद्यतनसत्रम् आसीत्। यदि सम्यक् रूपेण भवन्तः अधीतवन्तः तर्हि स्वमित्रैः साकं शेर् कर्तुम् अर्हन्ति। अग्रिमदिवसे पुनश्च एकस्मिन् नूतनविषये आलोचनां कुर्मः। तावत्पर्यन्तं विरमामि। वदतु संस्कृतं, जयतु भारतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रिः।